भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं चतुस्सप्ततितमः सर्गः। शबरीस्वर्गप्राप्तिः। तौ कबन्धेन तं मार्गं पम्पाया दर्शितं वने प्रतस्ततुर्दिशं गृह्य प्रतीचीं नृवरात्मजं। तौ शैलेष्वाचितानेकान् क्षौद्रकल्पफलान् द्रुमान् वीक्षन्तौ जग्मतुर्द्रष्टुं सुग्रीवं रामलक्ष्मणौ। कृत्वा च शैलपृष्ठे तु तौ वासं रामलक्ष्मणौ पम्पाया पश्चिमं तीरं राघवावुपतस्ततुः। तौ पुष्करिण्या पम्पायाः तीरमासाद्य पश्चिमम् अपश्यतां ततस्तत्र शबर्या रम्यमाश्रमम्। तौ आश्रममासाद्य द्रुमैर्बहुभिरावृतं सुरम्यम् अभिवीक्षन्तौ शबरीमप्युपेयतुः। तौ च दृष्ट्वा तथा सिद्धाः समुत्थाय कृताञ्जलिः रामस्य पादौ जग्राह लक्ष्मणस्य च धीमतः। पाद्यम् आचमनीयं च सर्वं प्रादाद्यताविधि। तामुवाच ततो रामः श्रमणीं संशितौ व्रतां। कच्चित्ते निर्जिता विघ्नाः कच्चित्ते वर्धते तपः कच्चित्ते नियतक्रोधः आहारश्च तपोदने। कच्चित्ते नियमा प्राप्ताः कच्चित्ते मनसः सुखं कच्चित्ते गुरुशुश्रूषा सफला चारुभाषिणी। रामेण तापसी पृष्टा सा सिद्धा सिद्धसम्मता शशंस शबरी वृद्धा रामाय प्रत्युपस्थिता। अद्य प्राप्ता तपःसिद्धिः तव सन्तर्शनान्मया। अद्य मे सफलं तप्तं गुरवच्च सुपूजिताः। अद्य मे सफलं जन्म स्वर्गच्चैव भविष्यति त्वयि देववरे राम पूजिते पुरुषर्षभ। चक्षुषा तव सौम्येन पूतास्मि रघुनन्दन। गमिष्यां यक्षयान् लोकान् त्वत्प्रसादादरिन्दम। चित्रकूटं त्वयि प्राप्ते विमानैरतुलप्रभैः इतस्ते दिवमारूढाः यानकं पर्यचारिषं। तैश्चाहमुक्ता धर्मज्ञैः महाभागैर्महर्षिभिः आगमिष्यति ते रामः सुपुण्यमिममाश्रमम्। स ते प्रतिगृहीतव्यः सौमित्रिसहितोतिथिः। तं च दृष्ट्वा वरान् लोकान् अक्षयांस्त्वं गमिष्यसि। मया तु विविधं वन्यं सञ्चितं पुरुषर्षभ तवार्ते पुरुषौ व्याघ्र पम्पायास्तीरसम्भवम्। एवमुक्त स धर्मात्मा शबर्या शबरीमितं। राघवः प्राह विज्ञाने तां नित्यम् अबहिष्कृतां। धनो सकाशात् तत्त्वेन प्रभावं ते महात्मनः। श्रुतं प्रत्यक्षमिच्छामि सन्द्रष्टुं यदि मन्यसे। एतत्तु वचनं श्रुत्वा रामवक्त्राद्विनिश्रुतं शबरी दर्शयामास तावुभौ तद्वनं महत्। पश्य मे गगनप्रख्यं मृगपक्षिसमाकुलं मदङ्गवनमित्येव विश्रुतं रघुनन्दन। इह ते भावितात्मानः गुरवो मे महावने जुहवां चक्रिरे देहं मन्त्रवन्मन्त्रपूजितम्। इयं प्रत्यक्स्थली वेदिः यत्र ते मे सुसत्कृताः पुष्पोपहारं कुर्वन्ति श्रमादुद्वेपिभिः करैः। तेषां तपः प्रभावेन पश्यात्याभिरघूत्तम द्योतयन्ति दिशः सर्वाः श्रिया वेद्योतुलप्रभाः। अशक्नुवद्भिस्तैर्गन्तुम् उपवासश्रमालसैः
चिन्तितेऽप्यागतान् पश्य सहितान् सप्तसागरान् कृताभिषेकैस्तैर्न्यस्ताः वल्कलापादपेष्विक अद्याभिनावशुष्यन्ति प्रदेशे रघुनन्दन देवकार्याणि कुर्वद्भिः यानीमानि कृतानि वै पुष्पै कुवलयै सार्धं म्लानत्वं नोपयान्ति वै कृष्णं वनमिदं दृष्टं श्रोतव्यं च श्रुतं त्वया तदिच्छाम्यभ्यनुज्ञात त्यक्तुमेतत् कलेबरं तेषामिच्छाम्यहं गन्तुं समीपं भावितात्मनां मुनीनामाश्रमो येषाम् अहं च परिचारिणी धर्मिष्ठं तु वच श्रुत्वा राघवः सह लक्ष्मणः प्रहर्षमतुलं लेभे आश्चर्यमिति चाब्रवीन् तामुवाच ततो रामः शबरीं संशितौ व्रताम् अर्चितोऽहं त्वया भक्त्या गच्छ कामं यथा सुखम् इत्युक्ता जटिला वृद्धा क्षीरकृष्णाजिनाम्बरा तस्मिन् मुहूर्ते शबरी देहं जीर्णं जिहासति अनुज्ञाता तु रामेण हुत्वात्मानं हुताशने ज्वलत्पावकसङ्काशा स्वर्गमेव जगामसा दिव्याभरणसंयुक्ता दिव्यमाल्यानुलेपना दिव्याम्बरधरा तत्र बभूव प्रियदर्शना विराजयन्ती तं देशं विद्युत्सौधामणीयता यत्र ते सुकृतात्मानः विहरन्ति महर्षयः तत्पुण्यं शबरीस्थानं जगामात्मसमाधिना। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे शबरीस्वर्गप्राप्तिर्नाम चतुस्सप्ततितमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।